योऽन्तः प्रविश्य मम वाचमिमां प्रसुप्तां सञ्जीवयत्यखिलशक्तिधरस्वधाम्ना अन्यांश्च हस्तचरणश्रवणत्वगादीन् प्राणान्नमो भगवते पुरुषाय तुभ्यम्। अनन्याश्चिन्तयन्तो मां ये जनाः पर्युपासते तेषां नित्याभियुक्तानां योगक्षेमं वहाम्यहम्। सदाशिवसमारम्भां शङ्कराचार्यमध्यमाम् अस्मदाचार्यपर्यन्तां वन्दे गुरुपरम्पराम्। गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुः साक्षात् परं ब्रह्म तस्मै श्रीगुरवे नमः। ओम शांति शांति शांति। परमश्रद्धेयाः परमपूज्याः अनवरतस्मरणीयाः एतस्य प्रभासतीर्थस्य अधिष्ठातारः प्रथमज्योतिर्लिङ्गाः भगवन्तः श्रीसोमनाथचरणाः भगवन्तः रसराजप्रभवः भगवन्तः पुराणपुरुषोत्तमाः अस्माकं सद्गुरवः पूज्याः गुरवः तथा च शास्त्रप्रणयिनः विद्याव्यासङ्गिनः श्रवणभक्तिनिष्ठाः संस्कृतभाषानुरागिणः सद्ग्रन्थं सेवमानाः समुपासकाः भवन्तः सर्वेपि सज्जनाः स्वजनाः। भगवतः पुराणपुरुषोत्तमस्य कृपाप्रसादेन विभोरवात्सल्येन अद्य पुनरेकवारं वैशाखमासे कृष्णपक्षे प्रतिपद्भौमवासरे एतदनुसारं मई मासस्य 13 दिनाङ्के 25 वर्षे विद्याव्यासङ्गं कर्तुं शास्त्रचर्चां कर्तुं भगवत्पादानां वाणीं गातुं श्रोतुं च अस्माभिः अवसरः सम्प्राप्तः। इदमस्ति अस्माकं सर्वेषां परमं सौभाग्यम्। अत्रावसरे भवत्सु विराजमानं परमात्मानं नत्वा भवतां समेषां हृदा मुदा स्वागतं च कृत्वा पुनरेकवारं वयं मङ्गलाचरणपूर्वकम् एतस्य सुमङ्गलग्रन्थस्य मिलित्वा यात्रां कुर्मः। सर्ववेदान्तसिद्धान्तगोचरं तमगोचरं गोविन्दं परमानन्दं सद्गुरुं प्रणतोऽस्म्यहम्। भगवत्पादाः श्रीमच्छङ्कराचार्याः स्वाध्यासापनयं कुरु इति ध्रुववाक्येन अज्ञाननिवारणाय विविधान् उपायान् दर्शयन्ति। तत्र तमोद्वाभ्यां रजःसत्त्वात् सत्त्वं शुद्धेन नश्यति तस्मात् सत्त्वमवष्टभ्य स्वाध्यासापनयं कुरु इत्यस्मिन् सन्दर्भे भारतीयपरम्परायाः दार्शनिकपरम्परायाः आध्यात्मिकपरम्परायाः पौराणिकपरम्परायाः यः एकः उत्तमः विषयः अस्ति। अन्येषु भारतीयग्रन्थान् विहाय अन्येषु ग्रन्थेषु अयम् एकः विषयः प्रायः न दृश्यते। तादृशः गुणयुक्तः विषयः अर्थात् सत्त्वरजतम इति त्रयाणां गुणानां चर्चा विहिता वर्तते। अत्र यदा गुणचर्चा आगच्छति तस्मिन् समये प्रकृतिः आगच्छति एव। कारणं प्रकृति इति शब्दे एव त्रयः गुणाः प्रोक्ताः सन्ति। एवं च अत्र उक्तं वर्तते सत्त्वं रजस्तम इति गुणाः प्रकृतिसम्भवाः निबध्नन्ति महाबाहो देहे देहिनमव्ययम्। तर्हि सत्त्वं रजस्तम इति गुणाः प्रकृतिसम्भवाः। निबध्नन्ति महाबाहो देहे देहिनमव्ययम्। तर्हि सत्त्वं रजस्तम इति गुणाः प्रकृतिसम्भवाः। निबध्नन्ति महाबाहो देहे देहिनमव्ययम्। तर्हि सत्त्वं रजस्तम इति गुणाः प्रकृतिसम्भवाः निबध्नन्ति महाबाहो देहे देहिनमव्ययम्।
प्रकृतौ एते गुणाः विराजन्ते। एवं च प्रकृति इति शब्दे एव त्रयः गुणाः सन्ति, अर्थात् प्रकृति शब्दस्य द्वौ महत्वपूर्णौ अर्थौ स्तः। यौ द्वौ अर्थौ अस्माभिः सदा सर्वदा मनसि धर्तव्यौ। एकः अर्थः अस्ति प्रकृतिः अर्थात् किम्? तर्हि प्र अर्थात् प्रथमा, कृतिः अर्थात् रचना। परमात्मनः विभुवरस्य ईश्वरस्य प्रथमा कृतिः, प्रथमा रचना इति प्रकृतिः। प्रकृतिशब्दस्य अयम् एकः लाक्षणिकः अर्थः अस्माभिः स्वीकर्तव्यः। पुनश्च द्वितीयः अर्थः भवति यत् प्रकृतिशब्दे एव त्रयः गुणाः सन्ति, तर्हि तत्र प्र इत्यस्य अर्थः भवति प्रकाशः, कृ इत्यस्य अर्थः भवति कृतिः कार्यम्, एवं च ति इत्यस्य अर्थः भवति तमस्, तमोगुणः, तमोगुणो वा। तर्हि अत्र अस्माभिः मिलित्वा त्रयाणामपि गुणानां चर्चा कर्तव्या इति न, किन्तु भगवत्पादाः कथयन्ति तस्मात् सत्वमवष्टभ्य, अर्थात् सत्वगुणस्याश्रयेण एतस्य अर्थात् अध्यासस्य, मिथ्याज्ञानस्य, भ्रमस्य, भ्रान्तेः निवारणं भवति। तर्हि श्रीमद्भगवद्गीतायां भगवता प्रकृति इति शब्देन त्रयः गुणाः दर्शिताः सन्ति। प्र अर्थात् प्रकाशः, सत्वगुणे प्रकाशः प्रकाश एव भवति। अत एव भगवता भगवद्गीतायां प्रोक्तं वर्तते यत् सर्वद्वारेषु देहेऽस्मिन् प्रकाश उपजायते, ज्ञानं यदा तदा विद्यात् विवृद्धं सत्वमित्युत। तर्हि अयम् एकः श्लोकः सत्वज्ञानाय कदाचित् पर्याप्तः वर्तते। किं कथयति? सर्वद्वारेषु देहेऽस्मिन् प्रकाश उपजायते, अर्थात् अस्माकं शरीरे यावन्ति द्वाराणि सन्ति तेषु सर्वेषु द्वारेषु प्रकाश उपजायते। सर्वत्र प्रकाशः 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 एतदेव अस्माभिः अनुभूयते। सत्वगुणस्य इदं चिह्नमस्ति, सत्वगुणस्य इदं लक्षणमस्ति। एवं च अग्रे उक्तं ज्ञानं यदा तदा विद्यात् विवृद्धे सत्वमित्युत। एवं च ज्ञानमपि एकः तादृशः विषयः वर्तते यस्य आविर्भावः बहिस्तादपि अपि भवति, आभ्यन्तरजगतः अपि भवति, किन्तु विशेषतः आभ्यन्तरजगतः भवति। ज्ञानस्य आविर्भावः, तर्हि विद्या ज्ञानम् इति अस्माकम् आभ्यन्तरजगति यदेकं तत्त्वं विद्यमानमस्ति तस्य अनुभूतिः एव अस्माभिः कर्तव्या भवति। यथा खनन खनित्रेण नरो वार्यधिगच्छति तथा गुरुगतां विद्यां शुश्रूषुरधिगच्छति। भूम्याः खननेन यथा स्वयं जलं ततः तस्मात् स्थानात् निर्गच्छति, तद्वत् गुरोः सेवया, गुरोः कृपाप्रसादेन तथा गुरुगतां विद्यां शुश्रूषुरधिगच्छति। भवतु विद्यायाः बहूनि स्थानानि सन्ति, किन्तु शास्त्रेषु प्रोक्तं वर्तते यत् द्वे स्थाने महत्वपूर्णे स्तः। विद्यायाः एकं स्थानमस्ति गुरुः, अस्माभिः विचार्यते ग्रन्थः, किन्तु ग्रन्थाध्ययनेन गुरवः न सञ्जाताः, गुरूणां कृपाप्रसादेन ग्रन्थाः सञ्जाताः। यथा वयं जानीमः
देवर्षि नारदस्य गुरोः कृपाप्रसादेन एव भगवता वेदव्यासेन पुराणानि रचितानि, विशेषतः श्रीमद्भागवतमहापुराणं जगते प्रदत्तम्। देवर्षि नारदस्य अर्थात गुरोः कृपाप्रसादेनैव वाल्मीकिना रामायणं रचितम्। एतस्य तात्पर्यं वर्तते पूर्वं ग्रन्थाः नासन् किन्तु गुरुः आसीत्। कथनस्य तात्पर्यं यत्र विद्या निवसति तत् प्रथमं स्थानम् अस्ति गुरुः। तथा गुरुगतां विद्यां शुश्रूषुरधिगच्छति। एवंच विद्यायाः ज्ञानस्य द्वितीयं स्थानं वर्तते स्वयं आत्मा। कारणं ज्ञानाधिकरणम् आत्मा। आत्मनः यल्लक्षणं प्रदत्तं वर्तते शास्त्रेषु तत्र ज्ञानस्य आधारः अर्थात् आत्मा। ज्ञानमस्ति समस्तस्य जन्तोर्विषयगोचरे, एतदपि अस्माभिः उच्यते मार्कण्डेयपुराणे। सर्वेषामपि जन्तूनां जीवानां प्राणिनां अन्तश्चेतसि आत्मनि ज्ञानं तिष्ठति। गुरोः आवश्यकता वर्तते अस्माकं चेतसि, अस्माकम् आत्मनि, अस्माकम् आभ्यन्तरजगति यद् ज्ञानमस्ति तद् ज्ञानं सुषुप्तावस्थायाम् अस्ति। गुरुं विना, अभ्यासं विना तद् ज्ञानं जागृतं न भवति। तस्य ज्ञानस्य अनुभूतिः न भवति। ज्ञानस्य अनुभूतिः एव निदिध्यासनं वर्तते। अतः पुनरेकवारं शुकरहस्यं स्मरामि। श्रवणं तु गुरोः पूर्वं मननं तदनन्तरं निदिध्यासनमित्येतत् पूर्णबोधस्य कारणम्। अर्थात् मनुष्यः पूर्णं बोधं तदानीं प्राप्नोति यदा सः सम्यक् प्रकारेण शृणोति। श्रवणेन कार्यं पूर्णं न भवति, पश्चात् मननं तदनन्तरं पुनः तेन मननं कर्तव्यं भवति। यदा श्रवणमननयोः ऐक्यं भवति, श्रवणमननयोः ऐक्यम्, एतयोः द्वयोः मध्ये पार्थक्यं नास्ति, पृथक्ता नास्ति, विभागः नास्ति, भेदः नास्ति। तयोर्द्वयोरैक्यं यदा भवति, तयोर्द्वयोर्मध्ये यदा अद्वैतवादः भवति तस्मिन् समये निदिध्यासनम् अर्थात् एतस्य निदिध्यासन शब्दस्य आविर्भावः भवति पूर्णबोधस्य कारणं। पश्चात् मनुष्यः सः जीवात्मा पूर्णः बोधयुक्तः भवति। किन्तु तदर्थम् अस्माकं चित्ते परमात्मना यद् ज्ञानं स्थापितं वर्तते, यस्मिन् रजः साम जजुर्मुखिजस्मिन् प्रतिष्ठिता रथना भाविवाराः, तर्हि रचः साम यजु अर्थात् त्रयोपि वेदाः, वेदत्रयी त्रयोपि वेदाः अस्मासु सुप्ताः सन्ति। येषां मन्त्राणां वयं गानं कर्तुं प्रभवामः, यान् मन्त्रान् वयं गायामः, यान् मन्त्रान् वयं वदामः, जटामाला शिखारेखा ध्वजो दण्डो रथो घनः अष्टौ विकृतयः प्रोक्ता क्रमपूर्वा महर्षिभिः अर्थात् विकृतिपाठसहितं मंत्रोच्चारणं क्रियते, तर्हि ते मंत्राः ये सुषुप्तावस्थायाम् आसन् ते जागृतावस्थायां समागताः। एतदेव अस्माभिः विचार्यते गुरुणा मंत्राः पाठिताः, गुरुणा एव पाठिताः, किन्तु वास्तविकरूपेण तथा वक्तव्यं न भवति। यद् गुरुणा मंत्राः पाठिताः वास्तविकरूपेण तथा वक्तव्यं भवति यद् मयि एते मंत्राः सुप्ताः आसन्, गुरोः कृपाप्रसादेन ते मंत्राः जागृताः। सत्वगुणः, सत्वेन एतत् कार्यं भवति। बोधप्रदानात्मकं कार्यं गुरुः करोति, किन्तु यत्र योग्यता अस्ति, पात्रता अस्ति, सातत्यम् अस्ति, सेवाभावः अस्ति, समर्पणम् अस्ति, प्रपन्नता अस्ति, शरणागति अस्ति, तर्हि तत्र गुरुः बोधप्रदानस्य कार्यं करोति। नान्यथा बोधितोऽपि बहुसूक्तिविस्तरैः किं खलो जगति सज्जनो भवेत्।
स्नापितोऽपि बहुशो नदीजलैर्गर्धभो किमुहयो भवेत् क्वचित्। गंगाजलेन यदि गर्दभः स्नाति चेत् किं हयः अश्वः भवति? न भवति। गंगास्नानेन गर्दभः अश्वः न भवति। तर्हि अत्र भगवत्पादाः कथयन्ति यदा सत्त्वगुणस्याश्रये त्वया स्थीयते तदा अज्ञानस्य निवारणं स्वतः भविष्यति। तदनन्तरं त्वया किमपि कर्तव्यं न भविष्यति, अपि तु सर्वं स्वतः भविष्यति। अतः उक्तं यदा सत्त्वे प्रवृद्धे तु प्रलयं याति देहभृत् तदोत्तमविदां लोकान् अमलान् प्रतिपद्यते। मरणावस्थायामपि यदि मनुष्यः सत्त्वगुणे भवति चेत् उत्तमं लोकं प्राप्नोति। अन्ते मतिः सा गतिः, अर्थात् अन्तकालेपि यदि अस्माकं मतिः सत्त्वगुणे अस्ति चेत् उत्तमलोकस्य प्राप्तिर्भवति। यदा सत्त्वे प्रवृद्धे तु प्रलयं याति देहभृत् तदोत्तमविदान् लोकान् अमलान् प्रतिपद्यते। भवद्भिः स्वाध्यायकार्यं कृतं स्यादिति मन्ये, अर्थात् भगवद्गीतायाः 14. तर्हि त्रयाणामपि गुणानां ज्ञानम् आवश्यकं, किन्तु विशेषतः सत्वगुणस्य अवलंबनं कर्तव्यं, सत्वगुणस्य आश्रयः कर्तव्यः। महापुरुषाः प्रायः सदा सर्वदा सत्वगुणे एव भवन्ति। अन्यानां गुणानां वा अन्ययोः गुणयोः तत्र स्थानमेव नास्ति। किन्तु मध्ये मध्ये अस्माभिः, यथा गतदिने अस्माभिः चर्चा कृता आसीत्, मध्ये मध्ये अस्माभिः प्रश्नः कर्तव्यः। स्वस्मै स्वयम् अयं जनः प्रष्टव्यः। किम्? ओ महाशय, इदानीं कस्मिन् गुणे असि त्वं? तर्हि पुनः अस्माकं जागरणं भवति। ओ, अयं तु मां पृच्छति, अहं कस्मिन् गुणे अस्मि? अर्थात् सत्त्वगुणे अस्मि। यदा यदा प्रश्नः क्रियते तदा तदा उत्तरम् इदम् एकमेव आयाति, यदहं सत्त्वगुणे अस्मि चेत् तेन सत्त्वाभ्यासः भवति, तेन अज्ञाननिवारणं भवति, तेन अध्यासापनयनं स्वतः भविष्यति। तर्हि एवं प्रकारेण भगवत्पादैः रजोगुणस्य तमोगुणस्य वा अभिवृद्धिर्भवति, तस्मिन् समये वासनानाम् आविर्भावः भवति। तर्हि सत्वगुणस्य एव महिमा गीतः वर्तते, अस्माभिः तदेव ज्ञेयमस्ति। अयं श्लोकः बहु महत्त्वपूर्णः अस्ति। तमोद्वाभ्यां रजस्सत्त्वात् सत्त्वं शुद्धेन नश्यति, तस्मात् सत्त्वम् अवष्टभ्य स्वाध्यासापनयं कुरु। महत्त्वपूर्णः अयं श्लोकः वर्तते। किमर्थं? तर्हि शास्त्रेषु यदि सरलतया ज्ञानं भवति चेत् विस्तारस्य आवश्यकता नास्ति, किन्तु शास्त्रे यदा यदा यत्र यत्र गुणविषयिणी चर्चा निर्गच्छति तस्मिन् समये बहु विस्तृततया कविना विद्वद्भिः योगिभिः समयः गृहीतः वर्तते। अतः एतस्मिन् विषये चर्चा कृता। यथा भगवद्गीतायां यदा गुणविषये चर्चा कर्तव्या आसीत् चेत् भगवतापि सम्पूर्णोऽपि एकः अध्यायः गृहीतः। अहं तस्मात् कारणात् कथयामि यदयं श्लोकः महत्त्वपूर्णः। यत्र यत्र गुणविषयिणी चर्चा भवति तत्र तत्र कालः अधिकः गृहीतः वर्तते विद्वद्भिः। कारणं स्पष्टता आवश्यकी वर्तते। यथा अस्माकं शरीरे सत्त्वगुणस्य आविर्भावः भवति चेत् सर्वेषु स्थानेषु प्रकाश उपजायते। तद्वत् लोभप्रवृत्तिरारम्भः कर्मणां समस्पृहा रजस्येतानि जायन्ते विवृद्धे भरतर्षभ। हे भरतर्षभ, हे अर्जुन, हे भारत, हे पार्थ, यदा रजोगुणस्याभिवृद्धिर्भवति तस्मिन् समये किं भवति? तर्हि लोभप्रवृत्तिरारम्भः, लोभकार्ये तव प्रवृत्तिः भवति, अर्थात् लोभवृद्धिर्भवति। तद्वत् पुनः उक्तं
अप्रकाशो प्रवृत्तिश्च प्रमादो मोह एव च तमस्येतानि जायन्ते विवृद्धे कुरुनन्दन। हे कुरुनन्दन, हे पार्थ, हे अर्जुन, यदा तमोगुणस्य वृद्धिर्भवति तस्मिन् समये यथा सत्वगुणस्य यत् स्वरूपमस्ति तस्मात् पूर्णं विपरीतं रूपम् अर्थात् तमोगुणः, तयोर्द्वयोः अंशात्मकं रूपम् अर्थात् रजोगुणः। एवं च मनुष्यस्य स्वभावः वर्तते, सः अधिककालं यावत् प्रायः रजोगुणे भवति, न सत्त्वे भवति न तमसि भवति। भगवद्गीतायां यथा भगवता गुणमहिमा गीतः वर्तते तद्वत् श्रीमद्भागवत महापुराणेपि गुणमहिमा गीतः वर्तते, किन्तु तत्र एकस्मिन् श्लोके प्रायः श्रीमद्भागवत महापुराणस्य तृतीयस्कन्धे मैत्रेयविदुरयोः संवादे अयं विषयः निर्गच्छति। एवं च तत्र विदुरः पृच्छति, मैत्रेयमुनिं पृच्छति, रजोधिका कर्मपरा दुःखे च सुखमानिनः मनुष्यस्य का व्याख्या, कः मानवः, कः मनुष्यः, कः नरः? तर्हि उक्तं रजोधिका कर्मपरा, प्रायः रजोगुणे भवति, प्रायः कर्मणि एव प्रवृत्तः भवति, विविधेषु कर्मसु एव यस्य प्रवृत्तिः अस्ति। दुःखे च सुखमानिनः, स्वयं दुःखे भवति किन्तु दुःखमेव सुखं मत्वा तस्य दुःखस्य अनुभवं करोति, किन्तु दुःखस्य सुखरूपेण अनुभवं करोति। वास्तविकरूपेण अस्ति दुःखं, किन्तु नरः मनुष्यः अर्थात् कः? तर्हि यद् दुःखम् अस्ति तद् दुःखमपि सः विचारयति इदं सुखमस्ति। इयं व्याख्या प्रदत्ता वर्तते नरस्य, मनुष्यस्य, मानवस्य। तर्हि अत्र यदा तमोगुणः नष्टः भवति, यदा रजोगुणः नष्टः भवति, तस्मिन् समये वासनानां क्षयः भवति। कारणं पश्चात् सत्वगुणः भवति, एवं च सत्वगुणस्य या वासना भवति सा वासना सात्विकी भवति। वासना तु सा अपि वर्तते, यथा श्रीमद्भागवत महापुराणे सप्तमस्कन्धे प्रह्लादस्य चरित्रं वर्तते पञ्चाध्यायेषु, तर्हि तत्र उक्तं सद्वासना। वासना तु अस्ति किन्तु सद्वासना अस्ति। भवतु पूर्वम् अस्माभिः पठितं यत् सद्वासनानामपि शनैः शनैः अस्माभिः क्षयः, त्यागः कर्तव्यः वर्तते, किन्तु सत्वगुणस्य यदा वृद्धिर्भवति तदा शनैः शनैः रजोगुणस्य, तमोगुणस्य या वासना वर्तते तस्याः वासनायाः नाशः आरम्भणीयः भवति, पश्चात् तस्य नाशः भवति। पश्चात् मनः शुद्धं भवति। यदा मनः निर्मलं भवति तदानीं कालान्तरे पुनः सात्विकी वासना या वर्तते तस्याः अपि क्षयः भवति। यदा मनः निर्मलत्वं प्राप्नोति पश्चात् सात्विकवासना अपि न भवति। तर्हि कार्यं वर्तते अस्माकं मनः निर्मलं भवेत्। कारणं मनः अपि द्विविधं प्रोक्तं वर्तते शास्त्रेषु। मनो हि द्विविधं प्रोक्तं, सदसद्, एकं सन्मनः, सन्मनः वा असन्मनः। मनो हि द्विविधं प्रोक्तं, शुद्धं चाशुद्धमेव च, अशुद्धं कामसहितं, शुद्धं कामविवर्जितम्। अस्माकं मनसि कामः भवति, कामः अर्थात् इच्छा, भावः, संकल्पः, विचारः। सः विचारः कदाचित् शुद्धः भवति, कदाचित् अशुद्धः भवति। तर्हि अशुद्धं मनः, अशुद्धं कामसहितं, यत्र कामना अस्ति, विचारः अस्ति, इच्छा अस्ति, तत् मनः अशुद्धं, शुद्धं कामविवर्जितम्। एकापि कामना नास्ति, एकापि इच्छा नास्ति। यथा देव्यापराधक्षमापनस्तोत्रे उक्तं वर्तते, न मोक्षस्याकाङ्क्षा भवविभववाञ्छापि च न मे। अर्थात् मोक्षस्यापि कामना नास्ति। कदाचित् एतादृशी स्थितिः अपि एतादृशी स्थितिः आगच्छति इति कृत्वा एतद् कथितं वर्तते। अस्मासु इयं स्थितिः वर्तते वा न इति तु अस्माभिः निर्णयः कर्तव्यः, किन्तु आदौ मोक्षस्य कामना कर्तव्या, पश्चात् शनैः शनैः तत्पदं प्राप्तव्यं यदा मोक्षस्य कामना अपि न भवति। किन्तु आदौ यदि कामना कर्तव्या अस्ति चेत् उत्तमा कामना कर्तव्या, कल्पना कर्तव्या, विचारः कर्तव्यः, कामना कर्तव्या,
मनोरथाः कर्तव्याः सन्ति चेत् उत्तमाः मनोरथाः, उत्तमाः इच्छाः, उत्तमाः विचाराः कर्तव्याः इति कृत्वा वेदेषु अपि उक्तं वर्तते तन्मे मनः शिवसङ्कल्पमस्तु। सङ्कल्पः कर्तव्यः अस्ति चेदपि शिवसङ्कल्पः कर्तव्यः। प्रारम्भदशायां तु इयं स्थितिः नागमिष्यति यदहं निर्विचारात्मकं मनः मयि वर्तते, विचारः एव नास्ति, कल्पना एव नास्ति, सङ्कल्पः एव नास्ति, इच्छा एव नास्ति। एतादृशी स्थितिः प्रारम्भदशायां नागच्छति। कस्यचित् महापुरुषस्य कृपाप्रसादः भवति, बहूनां जन्मनां तत् पुण्यं भवति चेत् कदाचित् तां स्थितिं प्राप्तुं शक्यते। किन्तु शनैः शनैः अस्माभिः तस्यां दिशि यात्रा कर्तव्या भवति। आदौ शुभसङ्कल्पाः कर्तव्याः, शिवसङ्कल्पाः कर्तव्याः। पश्चात् एका अवस्था आगच्छति यदा सङ्कल्परहितात्मिका स्थितिः भवति। क्लिष्टमस्ति, कठिनमस्ति, असम्भवं नास्ति, अशक्यं नास्ति। तर्हि अत्र पुनः यदा मनः निर्मलं भवति पश्चात् तत्र सात्विकी वासना अपि न भवति। तर्हि विशेषतः वयं प्रवृत्तिपरायणाः। यदा कदापि मनुष्यः किमपि किमपि करोत्येव। अत एव भगवद्गीतायां भगवता प्रोक्तं वर्तते। किं प्रोक्तमस्ति? न हि कश्चित् क्षणमपि जातु तिष्ठत्य कर्म कृत् कार्यते ह्यवशः कर्म सर्वः प्रकृतिजैर्गुणैः। न हि कश्चित् क्षणमपि जातु तिष्ठत्य कर्म कृत्। कर्म विना मनुष्यः एकं क्षणम् अपि स्थातुं न शक्नोति, अर्थात् प्रवृत्तिपरायणः अस्ति। शास्त्रेषु एकः प्रवृत्तिमार्गः अपि वर्तते, एकः निवृत्तिमार्गः अपि अस्ति। प्रवृत्तिमार्गः, निवृत्तिमार्गः। श्रीमद्भागवत महापुराणस्य तृतीयस्कन्धे एतयोर्द्वयोर्मार्गयोः भगवान् निगदति। तर्हि एकः भवति प्रवृत्तिमार्गः, एकः भवति निवृत्तिमार्गः। मनुष्यस्य जीवने अपि तादृशमेव भवति। यदा सः अध्यापयति, व्यवसायं करोति, उद्योगं करोति, व्यापारं करोति, चिकित्सां करोति, अध्यापयति चेत् प्रवृत्तिमार्गः। किन्तु पश्चात् एकः कालः आगच्छति। यथा सर्वकारेण कालः निर्धारितः वर्तते, 60 वर्षात्मकः कालः भवति, पश्चात् निवृत्तिमार्गः स्वयं सर्वकारेण उच्यते। यदिदानीम् एतस्य गमनस्य व्यवस्थां कुर्वन्तु, सौप्रस्थानिककार्यक्रमः, अर्थात् सुखपूर्वकम् इदानीं गच्छेत्। श्रीमद्भागवत महापुराणे माहात्म्ये तत्र गोकर्णः आत्मदेवमुद्दिश्य कथयति। गत 60 वर्षः तत्रापि तेन इदमेव प्रोक्तं वर्तते यत् 60 वर्षात्मकम् आयुः चेदिदानीं वानप्रस्थाश्रमः, गृहस्थाश्रमे न स्थातव्यं। तर्हि निवृत्तिकालः। तर्हि एकः भवति प्रवृत्तिकालः, एकः भवति निवृत्तिकालः। तर्हि अत्र अस्माभिः इदं ज्ञेयं वर्तते यत् निवृत्तिपरायणः, निवृत्तिनिरतं मुनिः। श्रीमद्भागवत महापुराणे शुकदेवाय परमहंसाय इदं विशेषणं प्रयुक्तं वर्तते। अर्थात् किमपि कर्तुम् अवशिष्टं नास्ति। स्वतः यद् भवति तद् भवतु, किन्तु कापि चिकीर्षा नास्ति। एवं प्रकारेण मनुष्यः प्रवृत्तिपरायणः भवति, अर्थात् रजोगुणे अधिकमात्रायां तिष्ठति। यदा तत्र जागृतः न भवति चेत् पुनः स एव रजोगुणः कालान्तरेण तमोगुणस्य स्थानं प्राप्नोति। एवं च मनुष्यः तमोगुणे भवति। वासनानाम् अभिवृद्धिर्भवति, इच्छानां बाहुल्यं भवति, भोगलालसा भवति, विश्रामः कर्तव्यः अस्ति, अन्यत् किमपि करणीयं नास्ति। प्रमादः भवति, मोहः भवति, आलस्यं भवति। तमोगुणस्य एतानि चिह्नानि सन्ति इति उक्तम्। यत् कार्यं मया करणीयमस्ति तत् कार्यम् अहं प्रातः कर्तुं शक्नोमि, किन्तु न करोमि, मध्याह्ने करिष्यामि।
मध्याह्नकालः भवति पुनः तदेव कार्यं पुनः स्मारयति। ओ मध्याह्नकालः जातः, ओ महाशय प्रातः त्वया एतत् कार्यं करणीयमासीत्, इदानीं कुरु। न सायं भविष्यति, इदानीं का त्वरा वर्तते, का आवश्यकता अस्ति, शनि भविष्यति, चिन्ता मास्तु। तर्हि एवं प्रकारेण यत् कार्यं करणीयमस्ति तस्मिन् कर्मणि तस्मिन् कार्ये शैथिल्यम् आगच्छति वा शैथिल्यम् आनयति, स प्रमादः। प्रमादः एवं च आलस्यम् इत्यनयोः भेदः वर्तते। सुभाषिते तथा उक्तं वर्तते, श्वः कार्यमद्य कुर्वीत। श्वः दिने यत् कार्यं करणीयमस्ति तत् कार्यम् अद्य कुरु। किन्तु मानवः यदा रजोगुणात् तमोगुणं प्रविशति तदानीं सः किं करोति, अद्य यत् कार्यं करणीयमस्ति तत् कार्यं श्वः करोति। श्वः अपि करिष्यति इति निश्चितं नास्ति, विचारयति, अद्य मास्तु श्वः भविष्यति। पश्चात् यदा श्वः अर्थात् द्वितीयः दिवसः आगच्छति चेत् पुनः वदति, इदानीं तु अवकाशदिवसाः सन्ति, अद्य करोमि, श्वः करोमि, परश्वः करोमि, का हानिः, परश्वः भविष्यति। प्रमादः। अवकाशदिवसेषु रिक्तकालेषु प्रायः मनुष्येण स्वकर्मणि शैथिल्यं प्रदर्श्यते, अयं प्रमादः। एवं प्रकारेण उक्तं। पश्चात् प्रचुरमात्रायां निद्रापरायणः भवति, निद्रां करोति। यदा क्लान्तः भवति स्वपिति, सुप्त्वा सुप्त्वा क्लान्तः भवति पुनः स्वपिति, कार्यं कृत्वा कृत्वा क्लान्तः भवति स्वपिति, सुप्त्वा सुप्त्वा पुनः क्लान्तः भवति पुनः स्वपिति। मनुष्यस्य अयं स्वभावः। आश्चर्यं भवति। मनुष्यं विहाय अन्येषु प्राणिषु जन्तुषु अयं गुणः न दृश्यते। अत्र गुणः अर्थात् दोषयुक्तः गुणशब्दः अत्र ध्वनिः। निद्रापरायणः भवति अर्थात् कश्चिद् मनुष्यः तादृशः भवति यस्मिन् समये समये कश्चित् देवः आगच्छति। यदिदानीं मयि अयं देवः प्रविष्टः तर्हि देवसृष्टिः भवति। किन्तु कश्चिद् मनुष्यः तादृशः भवति यस्मिन् समये समये कुम्भकर्णस्य प्रवेशः भवति। सः विचारयति, ओ सहसा मम शरीरे कुम्भकर्णस्य प्रवेशः सञ्जातः वर्तते, कथं तथा अनुभूयते, ओ निद्रा आयाति। तर्हि एवं प्रकारेण निद्राधिक्यं, विश्रामस्य आवश्यकता नास्ति तथापि विश्रामाधिक्यम् एतत् सर्वम् अर्थात् तमोगुणः, पश्चात् तस्य नाशः कर्तव्यः भवति। तर्हि तदर्थं किं कर्तव्यं, तर्हि विविधाः लालसाः सन्ति, इच्छाः सन्ति, कामनाः सन्ति, विचाराः सन्ति, तासां वा शनैः शनैः नाशः कर्तव्यः। कदाचित् लोभेन भवति, मनुष्ये लोभः वर्तते, लोभः रजोगुणस्य धर्मः अस्ति, लोभः रजोगुणस्य कार्यमस्ति। अतः एकः बालकः स्वगृहकार्यं न करोति, अवकाशदिवसेषु सः तथा विचारयति, इदानीं तु क्रीडायाः दिवसाः सन्ति, अध्ययनस्य दिवसाः न सन्ति। तथापि माता वा पिता वदति, ओ बालक, ओ बटुक, ओ बालक, पठनाय उपविश, यदि तव एतत् कार्यं पूर्णं भविष्यति चेदहम् इदं दास्यामि, एतत् करिष्यामि, अत्र मिलित्वा गमिष्यामः, तत्र भ्रमणं कृत्वा आगमिष्यामः। एवं प्रकारेण प्रलोभनं दत्वा कार्यं कारयति माता पिता वा। रजोगुणः। आदौ लोभः दर्शितः। यदि त्वम् एतत् कार्यं करोषि, झटिति करोति, प्रेम्णा करोति, स्वगृहकार्यं सम्पादयति वा होरात्मके काले त्वया यदि अध्ययनं क्रियते चेत् पुनः एतद् भोजनं पक्त्वा भोजयिष्यामि, तव भोजने रुचिः अस्ति, अयं पदार्थः रोचते, तर्हि अहं तद् निर्माय दास्यामि, पठनाय उपविश। तर्हि एवं प्रकारेण प्रलोभनं दत्वा अस्माभिः कार्याणि साध्यन्ते। तर्हि अयमपि एकः रजोगुणः। एवं प्रकारेण
मनुष्यस्य शरीरम् आदीनं कार्यं करोति, आदीनं कार्यं करोति। अर्थात् रजोधिकाः कर्मपराः कर्मणि एव प्रवृत्ताः सन्ति। रात्रिकालः निद्रायां गच्छति, दिवसे कर्माणि भवन्ति। अयम् उपदेशः श्री शुकदेव मुनिना द्वितीयस्कन्धस्य प्रारम्भे अर्थात् प्रथमे अध्याये एव दत्तः वर्तते। एवं च अयमेव उपदेशः प्रह्लादेन सप्तमस्कन्धे असुरबालकेभ्यः अपि प्रदत्तः वर्तते। दिवाचार्थे हया राजन्, रात्रौ रात्रिकालः निद्रायां गच्छति, दिवाचार्थे हया राजन्, दिवसः अर्थोपार्जने गच्छति, व्यवसाये गच्छति, उद्योगे गच्छति, अर्थात् कर्मणि प्रवृत्तः भवति। तर्हि अत्र सत्त्वगुणः कदा गच्छति? तर्हि अस्माभिः तु भगवतः विभुवरस्य कृपाप्रसादः अवगन्तव्यः भवति यत् प्रतिदिनं प्रातःकाले सत्त्वगुणः आगच्छति षड्वादनात्। इदमेकं सौभाग्यमस्ति, नान्यथा अस्माभिः प्रश्नः कर्तव्यः भवति, एवं च उत्तरे किमागमिष्यति तदपि निश्चितं न भवति। सत्त्वगुणः कदा आगच्छति, त्वं कदा सत्त्वगुणे भवसि इति यदि केनचित् पृष्टं चेदस्माभिः किम् उत्तरणीयं? तर्हि इदानीं तु अस्माकं पार्श्वे उत्तरं दातुम् अवसरः वर्तते। यदा अहं प्रातःकाले विवेकचूडामणिमाध्यमेन सत्त्वगुणे भवामि, चिन्ता मास्तु महोदय, महाशय, अहं सत्त्वगुणे भवामि। तर्हि अनेन प्रकारेण अस्माभिः सत्त्वगुणे स्थातव्यं वर्तते। सत्त्वगुणस्य आश्रयः करणीयः अस्ति। तेनाश्रयेण अध्यासापनयनं कुरु, तेन अध्यासनिवारणं भविष्यति इति अत्र भगवत्पादेनापि उक्तं, भगवता भगवद्गीतायामपि उक्तं। तर्हि द्वयोः महानुभावयोः इदं कथनं, नाम विष्णोः अपि इदं कथनं, शङ्करस्यापि इदं कथनं। कृष्णेन उक्तम् अर्थात् नारायणेन उक्तं, शङ्कराचार्येण उक्तम् अर्थात् भगवता शङ्करेण उक्तं। तर्हि हरिहरयोः इदं वचनं वर्तते इति धिया सत्त्वगुणे स्थातव्यं, तेन अज्ञाननिवारणं भविष्यति इति कथनस्य तात्पर्यम्। अस्तु, कालः सञ्जातः। द्वाभ्यां श्लोकाभ्यां सत्रमिदमस्माभिः भगवच्चरणयोः समर्प्यते। धर्मस्य विजयो भूयाद् धर्मस्य पराभवः, प्राणिनां चैव सद्भावः भूयाद्विश्वस्य मङ्गलम्। सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ओम शान्तिः शान्तिः शान्तिः। ओम।